ప్రభావపద్ధతిః శ్రీమాన్ వెంకటనాచార్యః కవితార్కికకేసరీ వేదాంతాచార్యవర్యో మే సన్నిధత్తాం సదా హృది శరణాగతసార్థవాహశీలాం శ్రుతిసీమంతపదప్రసాధనార్హాం శరణాగతసార్థవాహశీలాం श्रुतिसीमन्तपदप्रसाधनार्हां शरणागतसार्थवाहशीलां श्रुतिसीमन्तपदप्रसाधनार्हाम् अधिरङ्गमुपास्महे मुरारेः महनीयां तपनीयपादुके त्वाम् अधिरङ्गमुपास्महे मुरारेः महनीयां तपनीयपादुके त्वाम् अधिरङ्गमुपास्महे मुरारेः महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः कथयाम्बतिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषाम् कथयाम्बतिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषाम् कथयाम्बतिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषाम् मधुवैरिपरिग्रहेषु नित्यम् क्षमया त्वम् मणिपादुके समेता मधुवैरिपरिग्रहेषु नित्यम् क्षमया त्वम् मणिपादुके समेता मधुवैरिपरिग्रहेषु नित्यम् क्षमया त्वम् मणिपादुके समेता तदपि क्षमसे न किम् परेषाम् त्रिदशादीश्वरशेखरे निवेशम् तदपि क्षमसे न किम् परेषाम् त्रिदशादीश्वरशेखरे निवेशम् तदपि क्षमसे न किम् परेषाम् त्रिदशादीश्वरशेखरे निवेशम् द्वितयम् प्रतियन्ति रङ्गभर्तुः कतिचित् काञ्चन पादुके शरण्यम् द्वितयम् प्रतियन्ति रङ्गभर्तुः कतिचित् काञ्चन पादुके शरण्यम् द्वितयम् प्रतियन्ति रङ्गभर्तुः कतिचित् काञ्चन पादुके शरण्यम् अभयान्वितमग्रिमम् करम् वा भवती शेखरितम् पदाम्बुजम् वा अभयान्वितमग्रिमम् करम् वा भवती शेखरितम् पदाम्बुजम् वा अभयान्वितमग्रिमम् करम् वा भवती शेखरितम् पदाम्बुजम् वा भरताश्वसनेषु पादशब्दम् वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः भरताश्वसनेषु पादशब्दम् वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः भरताश्वसनेषु पादशब्दम् वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वम् नियतम् रामपदादभिन्नभूमा पठति त्वयि पादुके ततस्त्वम् नियतम् रामपदादभिन्नभूमा पठति त्वयि पादुके ततस्त्वम् नियतम् रामपदादभिन्नभूमा मकुटेषु निविश्य दिक्पतीनाम् पदमेव प्रतिपद्य दैत्यहन्तुः मकुटेषु निविश्य दिक्पतीनाम् पदमेव प्रतिपद्य दैत्यहन्तुः मकुटेषु निविश्य दिक्पतीनाम् पदमेव प्रतिपद्य दैत्यहन्तुः
परिरक्षसि पादुके पदं त्वं क्वनु भिद्येत गरीयसां प्रभावः परिरक्षसि पादुके पदं त्वं क्वनु भिद्येत गरीयसां प्रभावः परिरक्षसि पादुके पदं त्वं क्वनु भिद्येत गरीयसां प्रभावः जगतामभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः जगतामभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः जगतामभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नम् चरणद्वन्द्वमवैमिरङ्गभर्तुः युवयोः परिकर्मकोटिलग्नम् चरणद्वन्द्वमवैमिरङ्गभर्तुः युवयोः परिकर्मकोटिलग्नम् चरणद्वन्द्वमवैमिरङ्गभर्तुः पदरक्षिणि वत्सलानि कामम् रघुवीरस्य पदाम्बुजादपि त्वम् पदरक्षिणि वत्सलानि कामम् रघुवीरस्य पदाम्बुजादपि त्वम् पदरक्षिणि वत्सलानि कामम् रघुवीरस्य पदाम्बुजादपि त्वम् यतसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् यतसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् यतसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीता तपवारणैः शिरोभिः अभिगम्य मुकुन्दपादुके त्वाम् अपनीता तपवारणैः शिरोभिः अभिगम्य मुकुन्दपादुके त्वाम् अपनीता तपवारणैः शिरोभिः हरिताम् पतयो दुरापमन्यैः अनघच्छायमवाप्नुवन्ति भोगम् हरिताम् पतयो दुरापमन्यैः अनघच्छायमवाप्नुवन्ति भोगम् हरिताम् पतयो दुरापमन्यैः अनघच्छायमवाप्नुवन्ति भोगम् अपहाय सितासितानुपायान् अरविन्दे क्षणपादुके महान्तः अपहाय सितासितानुपायान् अरविन्दे क्षणपादुके महान्तः अपहाय सितासितानुपायान् अरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिम् त्वदसाधारणभोगसाभिलाषाः त्वदनन्यतया भजन्ति वृत्तिम् त्वदसाधारणभोगसाभिलाषाः त्वदनन्यतया भजन्ति वृत्तिम् त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति नवाविधैर्विपाकात् य इमे रङ्गनरेन्द्रपादुके त्वाम् प्रणमन्ति नवाविधैर्विपाकात् य इमे रङ्गनरेन्द्रपादुके त्वाम् प्रणमन्ति नवाविधैर्विपाकात् य इमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवम् प्रतीमः नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवम् प्रतीमः नियमेन तथापि पश्चिमस्य
प्रथमेनैव पराभवम् प्रतीमः अस्त्रभूषणतयैव केवलम् विश्वमेतदखिलम् बिभक्ति यः अस्त्रभूषणतयैव केवलम् विश्वमेतदखिलम् बिभक्ति यः अस्त्रभूषणतयैव केवलम् विश्वमेतदखिलम् बिभक्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसहधर्मचारिणी पादुके निखिलपातकच्छिदम् रामपादसहधर्मचारिणी पादुके निखिलपातकच्छिदम् रामपादसहधर्मचारिणी पादुके निखिलपातकच्छिदम् त्वामशेष जगतामधीश्वरीम् भावयामि भरताधिदेवताम् त्वामशेष जगतामधीश्वरीम् भावयामि भरताधिदेवताम् त्वामशेष जगतामधीश्वरीम् भावयामि भरताधिदेवताम् चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपत्याः चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपत्याः चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपत्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वा कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वा कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वा त्वयैव नित्यम् मणिपादरक्षे राजन्वती सृष्टिरियम् प्रजानाम् त्वयैव नित्यम् मणिपादरक्षे राजन्वती सृष्टिरियम् प्रजानाम् त्वयैव नित्यम् मणिपादरक्षे राजन्वती सृष्टिरियम् प्रजानाम् स्त्रीराज्यदोषप्रशमाय नूनम् निर्दिश्यसेनाथ विशेषणेन स्त्रीराज्यदोषप्रशमाय नूनम् निर्दिश्यसेनाथ विशेषणेन स्त्रीराज्यदोषप्रशमाय नूनम् निर्दिश्यसेनाथ विशेषणेन बिभर्षि नित्यम् मणिपादुके त्वम् विश्वम्भरम् धाम निजेन भूम्ना बिभर्षि नित्यम् मणिपादुके त्वम् विश्वम्भरम् धाम निजेन भूम्ना बिभर्षि नित्यम् मणिपादुके त्वम् विश्वम्भरम् धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयम् भक्तैरजस्रम् भवतीम् दधानैः तवानुभावश्चुलकीकृतोऽयम् भक्तैरजस्रम् भवतीम् दधानैः तवानुभावश्चुलकीकृतोऽयम् भक्तैरजस्रम् भवतीम् दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकाराम् मणिपादुके त्वाम् परस्य पुंसः पदसन्निकर्षे तुल्याधिकाराम् मणिपादुके त्वाम् परस्य पुंसः पदसन्निकर्षे तुल्याधिकाराम् मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमम् शेषगरुत्मदाद्याः उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमम् शेषगरुत्मदाद्याः उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमम् शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधारिणि त्वाम् मोहादनुत्तंसयताम् जनानाम् मुकुन्दपादाम्बुजधारिणि त्वाम्
మోహాదనుత్తం సయతాం జనానాం ముకుందపాదాంబుజధారిణి త్వాం మోహాదనుత్తం సయతాం జనానాం మూర్ధ్ని స్థితా దుర్లిపయో భవంతి ప్రశస్తవర్ణావలయస్తదీయాః మూర్ధ్ని స్థితా దుర్లిపయో భవంతి ప్రశస్తవర్ణావలయస్తదీయాః మూర్ధ్ని స్థితా దుర్లిపయో భవంతి ప్రశస్తవర్ణావలయస్తదీయాః భూమిశ్రుతీనాం భువనస్య ధాత్రీ గుణైరనంతా విపులా విభూత్యా భూమిశ్రుతీనాం భువనస్య ధాత్రీ గుణైరనంతా విపులా విభూత్యా భూమిశ్రుతీనాం భువనస్య ధాత్రీ గుణైరనంతా విపులా విభూత్యా స్థిరా స్వయం పాలయితుం క్షమానః సర్వం సహా శౌరిపదావనిత్వం స్థిరా స్వయం పాలయితుం క్షమానః సర్వం సహా శౌరిపదావనిత్వం స్థిరా స్వయం పాలయితుం క్షమానః సర్వం సహా శౌరిపదావనిత్వం స్థైర్యం కులక్షోణిభృతాం విధత్సే శేషాదయస్త్వాం శిరసా వహంతి స్థైర్యం కులక్షోణిభృతాం విధత్సే శేషాదయస్త్వాం శిరసా వహంతి స్థైర్యం కులక్షోణిభృతాం విధత్సే శేషాదయస్త్వాం శిరసా వహంతి పదప్రసూతా పరమస్య పుంసః పృథ్వీమహిమ్నా మణిపాదుకే త్వం పదప్రసూతా పరమస్య పుంసః పృథ్వీమహిమ్నా మణిపాదుకే త్వం పదప్రసూతా పరమస్య పుంసః పృథ్వీమహిమ్నా మణిపాదుకే త్వం దైత్యాధిపానాం బలినాం కిరీట నిక్షేపణంతే యది నాభ్యనందన్ దైత్యాధిపానాం బలినాం కిరీట నిక్షేపణంతే యది నాభ్యనందన్ దైత్యాధిపానాం బలినాం కిరీట నిక్షేపణంతే యది నాభ్యనందన్ రంకేశపాదావనిరంగధామ్నః సోపానతాం ప్రాప్య వహంత్యమీత్వాం రంకేశపాదావనిరంగధామ్నః సోపానతాం ప్రాప్య వహంత్యమీత్వాం రంకేశపాదావనిరంగధామ్నః సోపానతాం ప్రాప్య వహంత్యమీత్వాం శేషోగరుత్మాన్మణిపాదపీఠీ త్వం చేతి పాదావని విశ్వమాన్యాః శేషోగరుత్మాన్మణిపాదపీఠీ త్వం చేతి పాదావని విశ్వమాన్యాః శేషోగరుత్మాన్మణిపాదపీఠీ త్వం చేతి పాదావని విశ్వమాన్యాః తుల్యాధికారా యది కిన్ను సంతః త్వామేవ నిత్యం శిరసా వహంతి తుల్యాధికారా యది కిన్ను సంతః త్వామేవ నిత్యం శిరసా వహంతి తుల్యాధికారా యది కిన్ను సంతః త్వామేవ నిత్యం శిరసా వహంతి పరస్య పుంసః పరమం పదం తత్ బిభర్షి నిత్యం మణిపాదుకే త్వం పరస్య పుంసః పరమం పదం తత్ బిభర్షి నిత్యం మణిపాదుకే త్వం పరస్య పుంసః పరమం పదం తత్ బిభర్షి నిత్యం మణిపాదుకే త్వం అన్యాదృశాం వ్యోమసదాం పదాని త్వయ్యాయతంతే యదిదం న చిత్రం అన్యాదృశాం వ్యోమసదాం పదాని త్వయ్యాయతంతే యదిదం న చిత్రం అన్యాదృశాం వ్యోమసదాం పదాని త్వయ్యాయతంతే యదిదం న చిత్రం
पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनित्वम् पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनित्वम् पादौ मुरारे शरणं प्रजानां तयोस्तदेवासि पदावनित्वम् शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्माकमलासनाद्यैः अंगेषु रंगाधिपते श्रितेषु अन्येषु पद्माकमलासनाद्यैः अंगेषु रंगाधिपते श्रितेषु अन्येषु पद्माकमलासनाद्यैः अंगेषु रंगाधिपते श्रितेषु पदावनित्वामधिगम्य जातम् पदम् मुरारेरधिदैवतम् नः पदावनित्वामधिगम्य जातम् पदम् मुरारेरधिदैवतम् नः पदावनित्वामधिगम्य जातम् पदम् मुरारेरधिदैवतम् नः क्षणम् सरोजे क्षणपादुके यः कृतादरः किं कुरुते भवत्याः क्षणं सरोजे क्षणपादुके यः कृतादरः किं कुरुते भवत्याः क्षणं सरोजे क्षणपादुके यः कृतादरः किं कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रम् भ्रूकिङ्करास्तस्य पुरन्दराद्याः अकिञ्चनस्यापि भवन्ति शीघ्रम् भ्रूकिङ्करास्तस्य पुरन्दराद्याः अकिञ्चनस्यापि भवन्ति शीघ्रम् भ्रूकिङ्करास्तस्य पुरन्दराद्याः वहन्ति ये माधवपादुके त्वाम् पूह्यन्त एते दिवि निर्विघाताः वहन्ति ये माधवपादुके त्वाम् पूह्यन्त एते दिवि निर्विघाताः वहन्ति ये माधवपादुके त्वाम् पूह्यन्त एते दिवि निर्विघाताः हंसेन नित्यम् शरदभ्रभासा कैलासगौरेण ककुत्मता वा हंसेन नित्यम् शरदभ्रभासा कैलासगौरेण ककुत्मता वा हंसेन नित्यम् शरदभ्रभासा कैलासगौरेण ककुत्मता वा रुद्रम् श्रितो देवगणः स रुद्रः पद्मासनम् सोऽपि च पद्मनाभम् रुद्रम् श्रितो देवगणः स रुद्रः पद्मासनम् सोऽपि च पद्मनाभम् रुद्रम् श्रितो देवगणः स रुद्रः पद्मासनम् सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वमन्यम् क एष पादावनिते प्रभावः सत्त्वामनन्तो न पुनस्त्वमन्यम् क एष पादावनिते प्रभावः सत्त्वामनन्तो न पुनस्त्वमन्यम् क एष पादावनिते प्रभावः परस्य धाम्नः प्रतिपादनार्हाम् वदन्ति विद्याम् मणिपादुके त्वाम् परस्य धाम्नः प्रतिपादनार्हाम् वदन्ति विद्याम् मणिपादुके त्वाम् परस्य धाम्नः प्रतिपादनार्हाम् वदन्ति विद्याम् मणिपादुके त्वाम् यतस्तवैवाधिगमे प्रजानाम् दूरीभवत्युत्तरपूर्वमंहः यतस्तवैवाधिगमे प्रजानाम् दूरीभवत्युत्तरपूर्वमंहः यतस्तवैवाधिगमे प्रजानाम् दूरीभवत्युत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गात्
धनीयता येन समर्चिता त्वं धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वं धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वम् आसस्तदीयो मणिपादरक्षे लक्ष्म्यालकामप्यधरीकरोति वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामप्यधरीकरोति वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामप्यधरीकरोति पदेन विष्णोः किमुते तरेषाम् विसृज्य सङ्गम् समुपासते त्वाम् पदेन विष्णोः किमुते तरेषाम् विसृज्य सङ्गम् समुपासते त्वाम् पदेन विष्णोः किमुते तरेषाम् विसृज्य सङ्गम् समुपासते त्वाम् करोषि तान् किम् त्वमपेतकामान् कालेन पादावनिसत्यकामान् करोषि तान् किम् त्वमपेतकामान् कालेन पादावनिसत्यकामान् करोषि तान् किम् त्वमपेतकामान् कालेन पादावनिसत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदम् प्रभावात् अन्वेषयन्त्यागमिकम् निधानम् मातस्त्वया गुप्तपदम् प्रभावात् अन्वेषयन्त्यागमिकम् निधानम् मातस्त्वया गुप्तपदम् प्रभावात् अन्वेषयन्त्यागमिकम् निधानम् मूर्ध्ना दधानाम् मणिपादुके त्वाम् उत्तंसितम् वा पुरुषम् भवत्या मूर्ध्ना दधानाम् मणिपादुके त्वाम् उत्तंसितम् वा पुरुषम् भवत्या मूर्ध्ना दधानाम् मणिपादुके त्वाम् उत्तंसितम् वा पुरुषम् भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षादधिदैवतम् नः वदन्ति केचित् वयमामनामः त्वामेव साक्षादधिदैवतम् नः वदन्ति केचित् वयमामनामः त्वामेव साक्षादधिदैवतम् नः मूर्ध्ना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिता मूर्ध्ना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिता मूर्ध्ना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिता अदवीयसीम् विमुक्तेः पदवीमवयन्ति पादुके भवति अदवीयसीम् विमुक्तेः पदवीमवयन्ति पादुके भवति अदवीयसीम् विमुक्तेः पदवीमवयन्ति पादुके भवति इति श्रीपादुकासहस्रे प्रभावपद्धतिः तृतीया कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।